श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम्। एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः संधानं संहिता संधिः। सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्रीवरदगणेशकवचम्। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः। श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकम्। वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं। प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयमनशं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः। विनायको ललाटं मे विघ्नराजो भ्रुवौ मम।
पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तो हिरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातो चाधरो पात्वरिन्दनम् दन्तान्ममेकदन्तो व्याद्वक्रतुण्डोऽवताद्रसाम् गाङ्गेयो मे गलं पातो स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातो हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जन्तः पार्श्वयुग्मकम् प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिकिरीटी च गुह्यकम् विराटकोऽवता दूरो जानो मे पुष्पनन्दकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातो पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यानूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालयः दक्षिणे पातु संहारेण ऋते विरुर्भैरवः पश्चिमे मां महाकालो वावो वा कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामी सात्मकः प्रभाते शतपत्रो व्यात्सहस्रास्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातो शङ्खयुग्मं च पद्मभुः ॐ ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याधिर्षु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गङ्गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवे करस्था पारलौकिकी यम यम कामयते कामं तम तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पदकरीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणपाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षड्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयामम्बामद्रीसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमुकुटां नवनाथ सुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं
ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्रित गायत्री छन्दः श्रीमहागणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्रीवरदगणेशकवचम् श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयमनशं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तो हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातो चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याद्वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातो स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातो हस्तौ मूषकवाहनः
ऊरो ममावतान्नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जन्तः पार्श्वयुग्मकम् प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिकिरीटी च गुह्यकम् विराटकोऽवतादूरो जानो मे पुष्पनन्दकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यानूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालयः दक्षिणे पातु संहारेण ऋते विरुर्भैरवः पश्चिमे मां महाकालो वावो वा कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामीशात्मकः प्रभाते शतपत्रो व्यासहस्रास्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च पद्मभुः ॐ ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याधिर्षु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गङ्गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवे करस्था पारलौकिकी यम यम कामयते कामं तम तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पदकरीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणपाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षड्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयामम्बामद्रीसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमुकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात्
अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अरधीन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः श्री महागणपतिर्देवता ओम गंगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्रीवरदगणेशकवचम् श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकम्। वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयमनशं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तो हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातो चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याद्वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातो स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातो हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिकिरीटी च गुह्यकम् विराटकोऽवतादूरो जानो मे पुष्पनन्दकः
जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातो पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यानूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालयः दक्षिणे पातु संहारे नैऋते गुरुर्भैरवः पश्चिमे मां महाकालो वावो वा कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामीशात्मकः प्रभाते शतपत्रो व्यात्सहस्रास्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातो शङ्खयुग्मं च पद्मपुः ॐ ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याधिर्षु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गङ्गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवे करस्था पारलौकिकी यम यम कामयते कामं तम तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पदकरीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणपाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षड्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयामम्बामद्रीसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमुकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि
त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्रित गायत्री छन्दः श्रीमहागणपतिर्देवता ओम गंगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्रीवरदगणेशकवचम् श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्ष्यं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयमनशं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तो हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातो चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याद्वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातो स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातो हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिकिरीटी च गुह्यकं विराटकोऽवतादूरो जानो मे पुष्पनन्दकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातो पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यानूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु
पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालयः दक्षिणे पातु संहारेण ऋते विरुर्भैरवः पश्चिमे मां महाकालो वावो वा कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामीशात्मकः प्रभाते शतपत्रो व्यासहस्रास्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातो शङ्खयुग्मं च पद्मभुः ॐ ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याधिर्षु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गङ्गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवे करस्था पारलौकिकी यम यम कामयते कामं तम तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पदकरीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणपाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षड्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयामम्बामद्रीसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमुकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः
त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अरधेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्रितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्रीवरदगणेशकवचम् श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकम् वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयमनशं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गंशिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तो हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातो चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याद्वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिकिरीटी च गुह्यकम् विराटकोऽवता दूरो जानु मे पुष्पनन्दकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालयः दक्षिणे पातु संहारे नैऋते गुरुर्भैरवः पश्चिमे मां महाकालो वावो वा कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामी सात्मकः प्रभाते शतपत्रो व्यात्सहस्रास्तु मध्यमे
दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातो शङ्खयुग्मं च पद्मपुः ॐ ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याधिर्षु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गङ्गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवे करस्था पारलौकिकी यम यम कामयते कामं तम तं प्राप्नोति पाठतः अर्धरात्रे पठेन् नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पदकरीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणपाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षड्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयामम्बामद्रीसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमुकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरेश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्।